मम नाम अंकिता अस्ति। अहं शृगालस्य भूमिकां निर्वक्ष्यामि। मम नाम कशिशः अस्ति। अहम् अजस्य भूमिकां निर्वक्ष्यामि। मम नाम अर्चना अस्ति। अहम् अजशिशुस्य भूमिकां निर्वक्ष्यामि। एकं वनम् अस्ति। वने एका अजा अस्ति। सा स्वस्य पुत्रं वदति। पुत्र, अहं बहिः गच्छामि। अहं शीघ्रम् आगच्छामि। अत्र एव तिष्ठतु। अजा वनं गच्छति। शिशुः अपि अनुसरणं करोति। अकस्मात् शिशुः मार्गं विस्मरति। अतः सः रोदिति। तदा एकः शृगालः शिशुं पश्यति। किमर्थं रोदिति? चिन्ता मास्तु, सः मास्तु, समीक्ष्य नेष्यामि। मया सह चलतु। अहं भवतं न जानामि। भव कः? मम माता वदति। स अपरिचिन्ते यत् कुत्रापि न गन्तव्यः। पशु तत्र वृक्षं समीपं भवतः माता अन्विषति। शिशुः मातुः समीपं धावति। शिशुमुखात् घटनां श्रुत्वा अजा क्रुध्यति। अजा शृगालं प्रहलति। शृगालः पलायनं करोति। पुत्र, अपरिचिते कदापि विश्वासः नैव करणीयः। न मैत्री कर्तव्या, न कुत्रापि गन्तव्यम्। अस्तु।